खड्गैः परशुपट्टिशैः केचिच्च चिक्षुपशक्तिः केचित् वाचां तथा परे केचित् खड्गप्रहारैस्तु तेतां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि सत्राणि अस्त्राणि चेदिक लीलयैव प्रतिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तान्ना देवी स्तूयमानासुरर्षुभिः मुमोचासुरदेहेषु शस्त्राणि अस्त्राणि चेश्वरी सोऽविकृतो दुर्षडो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेषु हुताशनः असान् मुमुचेयां च युध्यमानारणेऽम्बिका स एव सत्यसम्भूता गणा शतसहस्रशः युधुस्ते परशुभिः बिन्दिपालासि पट्टिशैः नाशयन्तोऽसुरगणान् देवी शक्त्युपबृंहिता अवादयन्त पटहान् गणाः शङ्गां तथा परे मृदङ्गां च तदैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च सरसो निजगान महासुरान् समास चैवान्यान् घण्टासुन विमोचितान् असुरान् भुविवाचेन भक्त्वा चान्यान् अकर्षयत् केचिद्विधा कृतास्तीक्ष्णैः तड्कपातैस्तथा परे विबोधिता निपातेन गदया भुवि चेरते वेमुच्च केचित् उदिरं मुसलेन प्रसंहतः भूमौ विन्यासूलेन वक्षसि निरतरा चरौकेण कृत केचित् रणाजिरे चेनानुकारिण प्राणान् मुमुष त्रिदशार्धनाः केषाञ्चित् बाहवच्चिन्ना चिन्नग्रीवास्तथा परे चिरांसि पेतुरन्येषा मन्ये मध्ये विदारिताः विच्छिन्नजङ्गास्त्वपरे पेतुर्व्या महासुराः एकबाह्वक्षिशरणाः केचित् देव्या द्विधा कृताः छिलेऽपि सान्ये शिरसि पतिता पुनरुदिताः कबन्धा युधुर्देव्या गृहीत परमायुधाः नृतुश्चापरे तत्र युद्धे दूर्यलयासुताः छिन्नशिरसः खड्गचक्षुष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः पादितैरधनागाश्चैरसुरैश्च वसुन्धरा अगम्या च भवत् तत्र यत्र भूञ्च महारणः